ओम मुनित्रयं नमस्कृत्य युक्तिः परिभाव्यच वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणे भवामः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 15 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ वयं सूत्रं पठितवन्तः ह्रस्वे इति। तस्य सूत्रस्य अर्थः अस्माभिः ज्ञातः। ह्रस्वत्वविशिष्टे वर्तमानाद् यथाविहितं प्रत्ययाः भवन्ति इति। तत्र ह्रस्वो वृक्षः वृक्षकः इति पठितं। ततः संज्ञायां कन् इति अग्रिमं सूत्रं पठितं। ह्रस्वहेतुका या संज्ञा तस्यां गम्यमानायां कन् भवति इति तस्य अर्थः दृष्टः। वंशकः वेणुकः इति रूपद्वयं तत्र साधितं। कप्रत्ययस्य अयम् अपवादः भवति इत्यपि अस्माभिः तत्र दृष्टं। ततः कुटीचमीषुण्डाभ्यो रः इति सूत्रं पठितं। एभ्यः शब्देभ्यः रप्रत्ययः भवति ह्रस्वत्वे गम्यमाने इति अर्थः दृष्टः। ह्रस्वा कुटीरः, ह्रस्वा शमीरः, ह्रस्वा शुण्डारः, एवम् इमानि उदाहरणानि तत्र अस्माभिः साधितानि। ततः कुत्वा डुपुचु इति सूत्रम् अग्रे अस्माभिः पठितम्। तत्र कुतु इति शब्दात् डुपच इति प्रत्ययः भवति ह्रस्वार्थे गम्यमाने। अतः ह्रस्वा कुतुः कुतुपः इति उदाहरणं तत्र साधितं। तत्र शब्दस्य परिचयं यच्छता अमरकोशस्य पङ्क्तिः अपि लिखिता। कुतुः कृत्तिस्नेहपात्रं ह्रस्वा सा कुतुपः पुमान् इति। ततः अग्रे सूत्रं पठितं कासुकोणीभ्यां ष्टरच। आयुधविशेषः भवति कासुः। तत्र कासु अपि च गोणि इति आभ्यां शब्दाभ्यां ह्रस्वार्थे ष्टर्च् इति प्रत्ययः भवति। ह्रस्वा सा कासूतरी इति। कासूतरी इति एकं रूपं साधितं। गोणीतरी इति च अपरं रूपं साधितं। कासु शब्दः स्त्रीलिङ्गे अस्ति इति कथयितुं तत्र सा इति उदाहरणस्य मध्ये योजितं विशेषणत्वेन। तदनन्तरं वत्सोक्षाश्वर्षभेभ्यश्च तनुत्वे इति सूत्रम् अस्माभिः पठितं। वत्स उक्षन् अश्व ऋषभ एभ्यः तनुत्वविशिष्टवृत्तिभ्यः ष्टर्च् प्रत्ययः भवति इति तस्य अर्थः दृष्टः। तनुत्वं च नाम न्यूनत्वम् इति तस्य अर्थः दृष्टः। वत्सतरः इति उदाहरणं साधितम्, अर्थात् द्वितीयं वयः प्राप्तः। उक्षतरः, अश्वतरः, ऋषभतरः इति इमानि रूपाणि अपि साधितानि। किञ्च वृत्तिनिमित्ततनुत्वे एव अयं भवति प्रत्ययः इति अपि तत्र मूले एव उक्तम्। तदनन्तरं किञ्यत्तदो निर्धारणे द्वयोरेकस्य डतरच् इति सूत्रं पठितम्। अनयोः कतरो वैष्णवः नैव। ततः पूर्वं तत्र अर्थचिन्तनम् अस्माभिः कृतं। किं यत् तद् एतेषां नाम इति एतेभ्यः द्वयोः एकस्य निर्धारणे गम्ये निर्धार्यमाणवाचिभ्यः डतरच् इति प्रत्ययः भवति इति सूत्रस्य अर्थः दृष्टः। तत्र अनयोः कतरः वैष्णवः नाम कतरः इति उदाहरणं साधितं। यतरः ततरः इत्यपि साधितं। पुनः महाविभाषायाः अत्र आगमनकारणात् अथवा महाविभाषायाः अपि अत्र अधिकारवशात् तत्र पक्षे कः यः सः इत्यादीनि अपि उदाहरणानि सम्भवन्ति इत्यपि तत्र अस्माभिः दृष्टम्। ततः
वा बहूनां वा बहूनां जातिपरिप्रश्ने डतमच इति सूत्रम् अस्माभिः आरब्धम्। अस्य सूत्रस्य अर्थः दृष्टः। बहूनां मध्ये एकस्य निर्धारणे डतमच् प्रत्ययः विकल्पेन भवति इति तत्र अर्थः अस्माभिः दृष्टः। तत्र जातिपरिप्रश्नग्रहणम् आकरे अर्थात् महाभाष्ये प्रत्याख्यातं वर्तते इति तत्र उक्तम्। तस्मिन्नेव सन्दर्भे अस्माभिः कैयटस्य स्पष्टीकरणं कुर्वद्भिः तत्र अग्रे पठितं। किञ्च गतपाठस्य अन्ते व्याख्यायाः इमाः पङ्क्तयः तत्र दृष्टाः। अत्र वार्तिकं किमादिनां द्विबह्वर्थे प्रत्ययविधानात् उपाधेः आनर्थक्यम् इति पूर्वसूत्रे द्वयोः इति अत्र सूत्रे जातिपरिप्रश्ने इति च न वक्तव्ये इति च न कर्तव्ये इति भावः इति कैयटः। नाम कैयटाचार्येण इत्थं भाष्यस्य स्वारस्यं स्वीकृत्य प्रकृतसूत्रे जातिपरिप्रश्ने अपि च गतसूत्रे तत्र द्वयोः इति च पदं न कर्तव्यम् इति भाष्ये प्रत्याख्यातं वर्तते इति तत्र अस्माभिः गतपाठे चर्चितम्। इति एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयञ्च पञ्चदशः पाठः तद्धितेषु प्रागिवीयप्रकरणस्य सम्पन्नः। अधुना तावत् षोडशः पाठः तद्धितेषु प्रागिवीयप्रकरणस्य अस्य आरब्धो भवति। प्रत्याख्यानविचारानन्तरं व्याख्याता अग्रे कथयन् अस्ति। क्षेपार्थस्य तु अनविधानात् न ग्रहणम् इति तदाशयः इति। नाम परिप्रश्नग्रहणं सूत्रे न कर्तव्यं। तत्र युक्तिः या प्रदत्ता भाष्ये प्रत्याख्यातं तत्र क्षेपार्थकात् डतमचः प्रवृत्तिः नाम क्षेपार्थकात् किमः इति शब्दात् नाम किम् इति शब्दात् डतमचः प्रवृत्तिः न भवति। कुतः? अनभिधानादेव। नाम तथा अभिधानमेव नास्ति, तथा प्रयोगाः न सन्ति इति तत्र प्रतिपादयितुं यत्नः कृतः इति कथयति। पूर्वसूत्रे द्वयोरिति चेति बोध्यं। पूर्वसूत्रे द्वयोः इत्यपि तस्यापि तत्र ग्रहणं न कर्तव्यम् एवं खलु कथयति। तथा च कथमः येषां पाचकः शूरो देवदत्तः इत्यत्र क्रियागुणसंज्ञाभिः अपि निर्धारणे डतमच भवति। नाम परिप्रश्नार्थे एव भवति इति नास्ति। तत्र येषां नाम येषु कथमः पाचकः शूरः देवदत्तः वर्तते। देवदत्तः शूरः सन् पाचकोऽपि भवितुमर्हति। अतः तादृशस्य निर्धारणे सत्यपि तत्र नाम क्रियागुणसंज्ञादिभिः अपि निर्धारणार्थे तत्र डतमच प्रत्ययः भवितुम् अर्हति इति। एवं खलु। येषां कतरो देवदत्तः इत्यत्र बहूनाम् एकस्य निर्धारणे डतरच् भवति। तदपि सोऽपि सिद्धान्तः वर्तते। कतरो देवदत्तः इत्यत्र बहूनां निर्धारणेपि डतरच् प्रत्ययः भवति। डतरच् द्वयोः एकस्य निर्धारणे एव भवति इति नास्ति। बहूनां निर्धारणे अपि डतरच् प्रत्ययः भवति इति भाष्यस्य स्वारस्यम्। एवं खलु। अतएव प्रत्ययः इति सूत्रभाष्ये बहुश्वासीनेषु कञ्चित् पृच्छति कतरो देवदत्तः इति प्रयोगः सङ्गच्छते। नाम भाष्यकारेण स्वयमेव बहुषु तत्र निर्धारणार्थे डतरचः प्रयोगः कृतः वर्तते। अतः भाष्यप्रयोगप्रामाण्यमादाय वार्तिके कैयटस्य युक्तिञ्च पुरस्कृत्य गतसूत्रे द्वयोः प्रकृतसूत्रे च जातिपरिप्रश्ने इति पदस्य च प्रत्याख्यानं विधाय क्रियागुणसंज्ञाभिः निर्धारणे डतमच प्रत्ययः वक्तुं शक्यते। किञ्च
तत्र बहुषु निर्धारणे सति बहुषु निर्धारणे सति डतरज् अपि भवितुम् अर्हति भाष्यप्रयोगप्रामाण्यात् इति एते विषयाः डतमचः डतरचः च पक्षे अस्माभिः बुद्धौ स्थापनीयाः। सम्यक्। एतावत् विवरणं प्रदाय ततः अर्थं नाम उदाहरणानि कथयति अग्रे। किं कतरो भवतां कठः नैव कतमो भवतां कठः इत्यस्ति। कथयति गोत्रञ्च चरणैः सह इति कठस्य जातित्वम् इति। एवं खलु जातेरस्त्रीविषयादयोपधात् सकृदाख्यातनिर्ग्राह्यालिङ्गानाञ्च जनसर्वभाक् इत्यादि लक्षणपठनवेलायां तत्रैव अस्माभिः पठितं गोत्रञ्च चरणैः सह इति। अतः तत्र कठस्य जातित्वम् उक्तम् अस्ति। अतः तदनुगुणं प्रकृते अत्र जातिपरिप्रश्ने गम्यमाने डतमच् प्रत्ययः भवति। कतमो भवतां कठः कथयति वाग्रहणम् अकजर्थम् इति। नाम वाग्रहणेन पक्षेऽत्र अकच् अपि भवतु इति एतदर्थम् उक्तं वर्तते। नाम सर्वनामशब्दः यदि कश्चन तर्हि पक्षे डतमज् अपि भविष्यति अकच् अपि भविष्यति इति भावः उक्तं खलु मूले वाग्रहणम् अकजर्थम्। आं परन्तु ततः पूर्वं रूपद्वयमस्ति तदपि साधनीयं यतमः ततमः। एवं खलु यतमः भवतां कठः यतमः ततमः भवतां कठः ततमः। अत्रापि तद् डतरच् तद् क्षन्तव्यं तद् यद् डतमच् यद् तद् डतमच्। टेः इत्यनेन अद् इति टेः लोपः उभयत्र भविष्यति। अतः यतमः ततमः इति रूपद्वयं विभक्तिकार्यात् परं सम्पन्नम् अस्माकं सविधे लप्स्यते। एवं किल अधुना कथयन्नस्ति वाग्रहणम् अकजर्थं। नाम सूत्रे वाग्रहणं यत् कृतं वर्तते तत्तु अकजर्थं वर्तते इति भावः। अन्यथा महाविभाषया अपवादेन मुक्ते उत्सर्गस्य प्रवृत्तेः उक्तत्वात् अकच् न स्यात् इति भावः। अर्थात् अपवादेन मुक्ते पुनरुत्सर्गो न प्रवर्तते इति न्यायः अत्र उपस्थितः स्यात्। अयञ्च विषयः असकृत् तद्धितेषु अस्माभिः चर्चितः अस्ति। कथयति न च अव्ययसर्वनाम्नाम् अकच प्राक्टेः इति अधिकारत्वात् तदनुवृत्त्यैव सिद्धे वाग्रहणं व्यर्थमिति वाच्यं। तत्र प्रकृतसूत्रे वाग्रहणं न कर्तव्यं वा बहूनाम् इति न वक्तव्यं। यतोहि अव्ययसर्वनाम्नाम् अकच प्राक्टेः इत्यस्य अधिकारः अस्ति एव खलु। अतः यत्र सर्वशब्दः नैव सर्वनामशब्दः यत्र वर्तते तत्र स्वतः अकचः प्रवृत्तिः भविष्यति खलु। अतः वाग्रहणं व्यर्थमेव इति न वक्तव्यं। कुतः यहैव सूत्रे तदनुवृत्तिः नाम अकचः अनुवृत्तिः अत्रैव भवति। एवं खलु न तु पूर्वसूत्रे इति ज्ञापना। नाम अत्रैव तस्य अनुवर्तनं भवति प्राक्तनसूत्रे तु अनुवर्तनं न भवति इति ज्ञापनाय अत्र विशेषेण वाग्रहणं कृतं वर्तते इति आशयः। अतो डतरज् विषये नाकच्। अतः डतरज् प्रत्ययस्य विषये अकच् प्रत्ययः न सम्भवति न भवति इति सिद्धान्तः प्रतिपाद्यते। एवं खलु यकः सकः नाम अकचीकृते सति यद् तद् इति भवति। यकद् तकद् इति अकचि सति प्रातिपदिकं जायते। ततः डतमच् भवति तस्य नैव सुप्रत्ययः भवति त्यदादिनामः इत्यादीनि कार्याणि भवन्ति। यकः सकः इति एतद्रूपद्वयमपि सिद्धं भवति। अग्रे कथयति व्याख्याता महाविभाषयेति मूले उक्तं खलु पश्यन्तु महाविभाषया कः यः सः नाम पक्षे अनयोः प्रवृत्तिः नापि भवति। अतः कः यः सः इति एतद्रूपद्वयमपि सिद्धं भवति। एवं खलु ततः अग्रे किं कथयन्नस्ति पश्यामः।
अत एव अवक्षेपणे इति सूत्रे भाष्ये क एतयोः अर्थयोः विशेषः इति प्रयोगः सङ्गच्छते। पश्यन्तु, तत्रापि निर्धारणे सामान्यतया कः इति नाम डतमच् अथवा डतरच् न प्रयुक्तः। कः एतयोः अर्थविशेषः, डतमच् न कृतः तत्र। अन्यथा कथमः एतयोः अर्थयोः विशेषः इति कथयति स्म भाष्यकारः, परन्तु निर्धारणार्थे तत्र डतमज् भिन्नः सामान्यप्रयोगः कः इत्यपि प्रयुक्तः दृश्यते। अतः अत्र विकल्पेन डतमज् भवति इति भावः। अग्रे कथयति, तमवादयः प्राग् अवक्षेपणकनः नित्याः प्रत्ययाः इति तु प्रायिकम् इति भावः। नाम तमवादयः ये सन्ति प्राग् अवक्षेपणकनः नाम अवक्षेपणे कन् इति अग्रे पठिष्यते, ततः पूर्वं नित्याः प्रत्ययाः वर्तन्ते नाम नित्यतयाः प्रवर्तन्ते इति तु प्रायिकं। प्रायेण तद्भवति, क्वचिन्नापि भवति इति भावः। बाहुल्येन तथा अस्ति, क्वचिन्नापि अस्ति इति भावः। सम्यक्। अग्रे कथयति, किमोऽस्मिन्निति मूले उक्तं खलु, किमः अस्मिन् विषये डतरजपि इति। कोऽर्थः? वा बहुनाम् इति प्रकृतसूत्रविषये अपि इत्यर्थः। नाम तत्र प्रकृतसूत्रस्य विषये किं शब्दात् डतरच् प्रत्ययः अपि भवति। अतः यथा कतमः साध्यते तद्वत् कतरः इत्यपि भवति। किमः अस्मिन् विषये डतरजपि, तद् व्याख्यातमेव खलु, महाभाष्यस्य प्रामाण्यं दत्तमेव खलु। महाभाष्ये अस्मिन् अर्थे प्रत्ययः डतरजपि दृश्यते। अतः बहुनां निर्धारणे डतरजपि भवति। तदेव उक्तं वा बहुनाम् इति प्रकृतसूत्रविषये अपि इत्यर्थः। बहुषु आसीनेषु इत्याद्युदाहृतभाष्यप्रयोगादिति भावः। पूर्वं प्रयोगः दर्शितः खलु, किं बहुषु आसीनेषु कश्चित् कञ्चित् पृच्छति कतरो देवदत्तः इति। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रे च सूत्रं वर्तते एकाच्च प्राचाम् इति। सूत्रे एकात् इति प्रथमं पदं भवति, पञ्चम्यन्तम् इदं पदं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति, च इति अव्ययपदं भवति, प्राचाम् इति सप्तम्यन्तं भवति। सप्तमी क्षन्तव्यः, षष्ठ्यन्तं भवति, षष्ठीविभक्तेः बहुवचनान्तमिदं भवति। प्रकृते वा बहुनां जातिपरिप्रश्नयोः वा बहुनां जातिपरिप्रश्ने डतमच् इत्यस्मात् सूत्रात् डतमज् इत्यनुवर्तते। किं यत्तदोर्निर्धारणे द्वयोरेकस्य डतरच् इत्यस्मात् निर्धारणे इत्यनुवर्तते, एकस्य डतरच् इति च अनुवर्तते। व्याख्याता कथयति, शेषपूर्णेन सूत्रं व्याचष्टे डतरच् डतमच्च स्यात् इति। मूले पश्यन्तु, डतरच् डतमच्च स्यात् अनयोः नाम तत्र कस्मिन् अर्थे इति तु नोक्तं खलु। तत्र सूत्रार्थः व्याख्याता कथयति, पूर्वसूत्रद्वयविषये इति शेषः। तत्र किं यत्तदोर्निर्धारणे द्वयोरेकस्य डतर् च वा बहुनां जातिपरिप्रश्ने डतमच् इत्यनयोः अर्थयोः तत्र डतरजपि भवति डतमजपि भवति इति भावः। तर्हि तत्र उदाह्रियते मूले अनयोः एकतरः मैत्रः येषाम् एकतमः एकतरः एकतमः इति प्रयोगः निर्धारणे वर्तते। गतसूत्राभ्यां न प्राप्तम् इति कृत्वा अत्र इदं विधीयते। कुतः? यतोहि किं यत् तद् एतेभ्यः एव डतर् विहितः इति। अतः
अतः एकतरः मैत्रः एकतमः मैत्रः अनयोः वर्तते इति प्रयोक्तुं शक्यते इति भावः। अग्रे कथयति महाविभाषयैव सिद्धे प्राचाङ्ग्रहणं न कर्तव्यम् इति भाष्यं। नाम प्राचामिति ग्रहणमत्र न कर्तव्यम्, यतोहि महाविभाषया एव सिद्ध्यति खलु इति भाष्ये उच्यते। अतएव नाकजर्थं तद् नाम अकचः प्राप्त्यर्थम् अत्र प्राचाङ्ग्रहणं कृतं वर्तते इति नास्ति इति भाष्ये एव उक्तं वर्तते। अर्थात् प्राचाम् इत्यस्य ग्रहणमेव अत्र न कर्तव्यम् इति प्रतिपादितं वर्तते इति भावः। समीचीनं। ततः अग्रे अत्र सूत्रं वर्तते अवक्षेपणे कन् अन्तिमम् इदं सूत्रम् अस्य प्रकरणस्य भवति। अधुनैव वयम् अस्य विषये चर्चां कुर्वन्तः आस्म। तदिदं सूत्रम् अवक्षेपणे इति सप्तम्यन्तं पदं भवति। अवक्षेपण इति शब्दस्य एकवचने सप्तम्याः एकवचने कन् इति प्रथमान्तं भवति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते च अधिकाराः अत्र लभ्यन्ते। कोऽर्थः? अर्थः सरलः। अवक्षेपणार्थे गम्यमाने प्रातिपदिकात् स्वार्थे कन् प्रत्ययः भवति। अवक्षेपणार्थे विद्यमानात् प्रातिपदिकात् कन् प्रत्ययः भवति स्वार्थिकः इति वक्तव्यम् इति सूत्रार्थः। उदाह्रियते व्याकरण तत्र मूले अस्ति व्याकरणेन गर्वितः व्याकरणकेन गर्वितः व्याकरणकेन गर्वितः प्रकृते तद् व्याकरण इति शब्दात् कन् प्रत्ययः व्याकरणक विभक्तिकार्यं कृत्वा तृतीयाविभक्तेः एकवचने व्याकरणकः इति प्रयोगः सिद्धः भवति। अवक्षेपणं नाम निन्दा। व्याख्याता कथयति व्याकरणं हि स्वतो न कुत्सितं। व्याकरणं स्वयं कुत्सितं न भवति, किन्तु अधीतं सत् अध्येतृकुत्सा हेतुभूतगर्वम् आवहत् अवक्षेपणं। नाम पठितवान् व्याकरणं, पठित्वा ज्ञातं कः शब्दः कथं व्युत्पादनीयः, एवं खलु। शब्दानां ज्ञानं प्राप्तवान्, लौकिकानामपि वैदिकानामपि। तर्हि अहमेव सर्वं जानामि, अहं तु विद्वान् अस्मि, पाणिनिः अपि मत् अधः, अहं तु उपरि अस्मि, जगत् सर्वं मूर्खः अस्ति, शास्त्रान्तराणि यानि सन्ति व्याकरणे तराणि तेषु किमपि नास्ति, पाणिनिमेव सर्वं अहमेव सर्वं जानामि इति गर्वेण यः वर्तते सः तत्र अयं प्रयोगः व्याकरणकेन गर्वितः इति। नाम तदेव व्याकरणं कुत्सितं नास्ति, परन्तु अधीतं सत् अध्येतृकुत्सा हेतुभूतगर्वम् आवहत् अवक्षेपणं। नाम तद् अधीत्य, नाम तद् व्याकरणम् अधीत्य अस्मिन् गर्वम् अहङ्कारः अभिमानम् उत्पन्नं वर्तते इति। समीचीनम्। अग्रे कथयति ननु अवक्षेपणं कुत्सा अर्थात् निन्दा। तत् कथं व्याकरणम् अवक्षेपणं स्यात्? नाम व्याकरणम् अवक्षेपणं नाम निन्दितं कथं स्यात्? कथयति कुत्सिते इत्यनेन गतार्थं चेत् इदं न कुत्सिते इति पूर्वं पठितं खलु, तेनैव अत्र कप् प्रत्ययः भवितुम् अर्हति खलु, तेनैव गतार्थता भवति खलु, नाम तेनैव रूपसिद्धिः भवति खलु इत्यतः येनेतर इति पश्यन्तु मूले उक्तं किम्, येन इतरः कुत्स्यते तदिहोदाहरणं स्वतः कुत्सितं न तु कुत्सिते इत्यस्य। एवं खलु। नाम व्याकरणं स्वयं कुत्सितं न, परन्तु व्याकरणद्वारा यः अन्यः कुत्स्यते निन्द्यते तद् अत्र उदाहरणं भवति। नाम व्याकरणं पठित्वा कश्चन अन्यः यः अभिमानं प्राप्तवान् वर्तते, गर्वितः जातः वर्तते,
गर्वः निन्दितं कर्म खलु, अहङ्कारः निन्दितं कर्म खलु। अतः तदत्र उदाहरणं भवति। स्वतः कुत्सितं तु कुत्सिते इत्यस्य, नाम यः स्वयमेव, यदि स्वयमेव कुत्सितं वर्तते, इदं व्याकरणं स्वयमेव निन्दितं वर्तते, अत्र सिद्धान्तः एव नास्ति, पूर्वं किमपि कथयति अनन्तरं किमपि कथयति, सम्यक्तया न रचितम् इदं व्याकरणं। तत्र तु कुत्सिते इत्यस्य एव, तत्र कुत्सिते इत्यनेन एव तत्र निर्वाहः भवितुम् अर्हति, तत्सत्यं। परन्तु अत्र तु किञ्चित् अर्थभेदः अस्ति, सूक्ष्मः अर्थभेदः वर्तते। अत्र तु व्याकरणद्वारा यः निन्दितः भवति, यः कुत्स्यते, तस्मिन् अर्थे अत्र तादृशनिन्दार्थे अत्र कन् प्रत्ययो भवति इति भावः। कथयति अवक्षेपणशब्दः कर्णे लुडन्ति इति भावः। अवक्षेपण इत्यत्र कर्णे लुडन्तः भवति, अतः तत्र तृतीयान्ततया उदाहरणं दत्तं व्याकरणकेन गर्वितः, नाम व्याकरणाध्ययनेन अहमेव सर्वं जानामि इति अहङ्कारवशात् यः निन्दितः सञ्जातः, तादृशः गर्वितः अत्र विवक्षितः भवति इति भावः। कथयति इति तद्धितेषु प्रागिवीयप्रकरणं, नाम प्रागिवीयप्रकरणं सम्पन्नं, ग्रन्थकारोऽपि कथयति इति तद्धितेषु प्रागिवीयप्रकरणं, नाम इदं प्रागिवीयप्रकरणम् अत्र सम्पन्नं भवति। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य षोडशः अन्तिमः च पाठः अस्माकं क्रमे एषः सम्पन्नो भवति। एवञ्च मित्राणि, उपान्तिमम् इदं प्रकरणं तद्धितस्य सम्पन्नतां गतम्। अग्रिमम् अन्तिमं प्रकरणं स्वार्थिकप्रकरणं, तदपि प्रागिवीयप्रकरणवत् बृहत्प्रकरणं भवति। तद् अन्तिमं प्रकरणम् अस्माभिः तद्धितप्रकरणस्य अग्रिमे पाठे तस्य आरम्भः करिष्यते। ततः एकं लघुप्रकरणम् इतोपि अग्रे आगमिष्यति, द्विरुक्तप्रकरणं। परन्तु तद्धितप्रकरणस्य तत्र स्वार्थिकप्रकरणम् अग्रे अस्माभिः पठिष्यते। एवं किल, नाम इतः पूर्वमपि मध्ये एव इवे प्रतिकृतौ इत्यतः यद्यपि अस्माभिः पूर्वमेव स्वार्थे प्रत्ययः, ततोपि पूर्वं स्वार्थे एव प्रत्ययः आरब्धः वर्तन्ते, परन्तु तत्र कश्चन विशेषः पृथक्तया ग्रन्थकारेण उक्तः। इतः अग्रे तु साक्षात् स्वार्थिकप्रकरणम् एव, नाम तस्य नाम अपि स्वार्थिकप्रकरणमित्येव कृतं वर्तते। अतः तत्प्रकरणस्थान् विशेषान् वयम् अग्रे द्रक्ष्यामः। एवञ्च अद्यतनपाठः प्रकरणं च अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः।